राम राम जय राजा राम, राम राम जय सीताराम, राम राम जय राजा राम, राम राम जय सीताराम. श्रीमद् वाल्मीकि रामायण सुंदरकांड पारायणम 55th sargam. Here the sage Valmiki is explaining about the Hanuman after firing the place of Sri Lanka. He is much worried. The chapter is 55th chapter. All are requested to pray for yourself and your family and surroundings and all neighborhood places to have a good health and wealth. पंचाशः सर्गः हनुमद्राशः लंकां समस्तां संदीप्य लांकूलाग्निं महाबलः निर्वापयामास तथा समुद्रे हरिसत्तमः संदीप्यमानां विध्वस्तां त्रस्तरक्षोघनाम्बुरीम् अवेक्ष्य हनुमल्लकां चिन्तयमास वानरः दश्याभूत् सुमसहस्रांशः गुत्सात्मध्यजायत लंकां प्रदहता कर्म किं स्विद्घृतमिदं मया धन्यास्ते पुरुषश्रेष्ठा ये पुन्त्या गोपमुक्तिदं निर्दन्ति महात्मानो दीप्तमग्निमिवाम्बसा गृद्धः पापं नरः घुर्यात् गृद्धो हन्यान् गुरुणभिः गृद्धवर्षया वाचा नरः सातु नदि शिवेत् वाश्यावाश्यं भृगुपितो न विजानाति गर्हिषित् न कार्यमस्ति गृद्धस्य नावाच्यं विद्यते क्वचित् यः समुद्भतितं क्रोधं शमयैव निरस्यति यदोरगस्त्वत्यं जीर्णं च वै पुरुष उच्यते तिगस्तु मां सुदुर्बुद्धिं निर्लज्जां पापकृत्तमम् अचिन्तयिध्वातां सीतामग्निदं स्वामी घातदम् यदि दग्धाद्वयं लङ्का नूनमार्याभिजानकी तक्तादेन मया भर्दुर्हतं कार्यमजानता यदर्धमयमारम्भ स्तं कार्यमवसादितं मया हि दहता लङ्का न शीता परिरक्षिता ईषत्कार्यमितं कार्यं कृतमाशिन्न संशयः दश्य क्रोधाभिभूतेन मया मूलक्षयघृतः विनष्टा जानकी नूनं न ह्यदर्थप्रदृश्यते लङ्कायां कच्चिदुत्ते स सर्वा भस्मीकृता पुरिः यदि तद्विहतं कार्यं मम प्रञ्जाविपर्ययात् इहैव प्राणसन्ध्यासो ममाभिहृद्य रोचते किमग्नौ निपतां यद्य आहोस्वित् पटमामुखे शरीरमाहो सन्ध्वानां तत्मिषागरवासिनां गतं हि जीवता शक्ये मया तृष्टुं हरीश्वरः धौवा पुरुषार्धूलौ कार्यशर्वादुलकादिना मया खलु ततवेतं रोषदोषत् प्रदर्शितं प्रतिदं त्रिषु लोकेषु कवित्वमनवस्थितं तिगस्तु राजसं भावमनीसमनवस्थितम् ईश्वरनोऽपि यत्राघन्मया सीता न रक्षिता विनष्टायां तु सीतायां दावुभौ विनशिष्यत दयोर्विनाशे सुग्रीवः सपन्दुर्विनशिष्यति एतदेव वशश्रुत्वा भरतो भ्रातृत्वश धर्मात्मा सहसदृघ्न गतं शक्ष्यति जीवितुम् इक्ष्वाकुवन्ने धर्मिष्ठे कथेनाचमसंशयं भविष्यति प्रजा शर्वा शोकसन्तापपीडिता ददहं भाग्यब्रहितो लुब्धधर्माससङ्ग्रह रोषदोषपरिदात्मा व्यग्धं लोकविनाशनः इति चिन्तयस्
यस्तस्य निमित्तान्यबुभुरेदिरे पूर्वमभ्युपलब्धानि साक्षान् पुनरचिन्तयते अथवा चारु सर्वाङ्गी रक्षिता स्वेन तेजसा नविष्यति कल्याणी नाग्निरग्नौ प्रदर्शते न हि धर्मात्मनस्तस्य भार्यामभिददेजसः स्वचरित्राभिगुब्धां तां स्पृष्टुं गर्हति भावगः नूनं रामप्रभावेण वैदेह्यः सुहृदेन च यन्मां दहनकर्मायं नादहद्धव्यवाहन त्रयानं वरदादीनं प्राद्रूणां देवताचया रामस्यच्छमनघान्दसा कथं विनश्यति यद्वा दहनकर्म अयं शर्वद्रप्रबुद्धयः न मे दहति शाङ्कूलं गदमार्यायं प्रदर्शति पुनश्चादिन्दयत्तत्र हनुमान् विस्मितस्थिता हिरण्यनाभस्य गिरेर्जलमध्ये प्रदर्शनं तपसा सद्यवाग्येन अनन्यध्वाचपर्दरी अभिसा निर्दहेणग्निं नद्धामग्निः प्रदर्शति सत्तदा सिन्धं स देव्या धर्मपरिग्रहं कश्यवा हनुमान् वाद्यं चारणानामहात्मनम् अहो गलुकृतं कर्म दुष्करिं हि हनुमताः अग्निं विसृजा आपीष्णं भीमं राक्षससद्मिने प्रबलायुधरक्षस्त्री बालवृद्धशमाकुला जनकोलाहलान्माता गृद्धन्ति वात्रिकन्तरे दग्धेयं नगरी लङ्का साट्टप्राहारधोरणः जानकी न च दग्धेति विस्मयो अद्भुत एव नः इति शुश्राव हनुमान् वासं धाममृतो भवान् बभूव शास्य मनसो हर्षस्दत्कालसम्भवः सनिमित्तैश्च दुष्टार्दैः कारणैश्च महागुणैः ऋषिवाग्यैश्च हनुमान् अभवत् प्रीतमानसः ददः कविप्राब्ध मनोरथार्थ दाप्मटाक्षं राजसुतां विदित्वा प्रत्यदर्शादक्षं पुनरेव दृष्ट्वा प्रतिप्रणाममतिं सागर प्रतिप्रणायाममतिं सकार इति श्रीमद्रामायणे सुन्दरकाण्डे पञ्चपञ्चाशः सर्गः. Thus, this Srimad Valmiki Ramayana Sundarakanda Parayana, the sage Valmiki in his 55th Sargam, here after the firing of the Sri Lanka places, the Hanuman is much worried. These are all the chapter of totally 36 slokams covered in this. All are requested to chant this mantra. Is a very powerful mantra. Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram, Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram, Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram, Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram. जय बोल आंजनेय स्वामी की जय.